सुवर्णरजतस्रजा चन्द्राम् हिरण्मये लक्ष्मीम् जातवेदो महावहा ताम् जातवेदो लक्ष्मीमनपगामिने यस्याम् हिरण्यम् बिन्देयम् गामश्वम् पुरुषानहम् अश्वपूर्वाम्रथमध्याम् हस्तिनादप्रबोदिनी श्रियम् देवेमुपग्व हे श्रेर्मा देवे जुषता काम् सोऽस्मिताम् हिरण्यप्राकारा मार्द्राम् ज्वलन्ते तृप्ताम् अर्पयन्ते पद्मेताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्ठामुदारा ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् आदित्यवर्णेतपसोदिजातो वनस्पतिस्तव वृक्षोदल्वः तस्य फलानि तपसानुदन्तुमायाम् परायाश्च वाक्यालक्ष्मी उभैतुमाम् देवसगः कीर्तिश्च मणिना सह दुर्भूतोऽस्मिराष्ट्रेस्मिन् कीर्तिमृद्धिम् ददातु मे श्रुत्विपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् च सर्वा निर्नुद मे गृहा गन्धद्वारा दुरादर्शान्नित्यपुष्टाङ्गिने एश्वरे गुम् सर्वभूतानाम् तामिहो बह्वये श्रियम् मनस पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिने आपश्रजन्धु स्निग्धानि चिक्ले गृहे ेवे मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् बिङ्गलाम् पद्ममालिनी चन्द्राम् हिरण्मये लक्ष्मीम् जातवेदो महावः आर्द्राम् व्यकरिणीम् यष्टिम् सुवर्णाम् हेममालिनी सूर्याम् हिरण्मयेम् हे लक्ष्मीम् जातवेदो मह ताम ताम् जातवेदो जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वा विन्देयम् पुरुषानहम् यः शुचिप्रयतो भूत्वाजो यादाज्वमन्वहम् श्रियः पञ्चदश च कामः स जपेत् पद्मानने पद्मवोरो पद्माक्षे पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षेम्येन सौख्यम् लभाम्यहम् अश्वदाये गोदाये महा मेजुषताम् देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनम् धान्यम् हस्त्यश्वादिगवेरथम् प्रजानाम् भवसि माता आयुष्मन्दम् करोतु मा धनमग्निर्दनम् वायुर्धनम् सूर्योधनम् वधो धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैनरे य सोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो ददातु सोमिना न क्रोधो न च मात्सर्यम् न लोभो भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसोक्तम् जपेत् सदा वर्षन्तु देवि दिवो अप्रस्य विद्युतः रोहन्तु सर्वभेजान्यमब्रह्म द्विषो जहे पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले तु वत्पादपद्मम् मयि सन्निधस्व या सा पद्मासनस्ता विपुलकटितटे पद्मपत्रायताक्षी गम्भीरावर्तनाविस्तनभरनमिता शुभ्रवस्त्रोर्तरेया लक्ष्मीर्दिव्यैर्गरेन्द्रैर्मण गदिशै स्नापिताहे मकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीम् शेरसमुद्रराजधनयाम् श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेव वनिताम् लोकैकदेवाम् गुराम् श्रीमन्मन्द कटाक्षलब्धविभव त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्द प्रिया सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतिमुद्राम् करैर्व